ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ఓం శ్రీ గురుభ్యో నమః. హరి ఓం. ప్రథమోధ్యాయః ఫ్రమ్ శ్లోక నంబర్ 51 until శ్లోక నంబర్ 75. కుండలీ కుమారి కుటిలే చండీ చరాచర సవిత్రి చాముండే గుణినీ గుహారిణీ గుహ్యే గురుమూర్తే త్వాం నమామి కామాక్షి. శ్లోక నంబర్ 51. జ్ఞానేపి సతి పశ్యైతాన్ జ్ఞానేపి సతి పశ్యైతాన్ జ్ఞానేపి సతి పశ్యైతాన్ జ్ఞానేపి సతి పశ్యైతాన్ పతంగాన్ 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 చావచంచుషు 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 చావచంచుషు. ఫుల్ లైన్. జ్ఞానేపి సతి పశ్యైతాన్ పతంగాన్ చావచంచుషు. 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 కణమోక్షాదృతాన్మోహాత్ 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 పీడ్యమానానపి క్షుధా పీడ్యమానానపి క్షుధా పీడ్యమానానపి క్షుధా పీడ్యమానానపి క్షుధా. మానుషామనుజవ్యాఘ్ర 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 సాభిలాషాసుతాన్ ప్రతి సాభిలాషాసుతాన్ ప్రతి సాభిలాషాసుతాన్ ప్రతి సాభిలాషాసుతాన్ ప్రతి. Since we have a visarga followed by a sa, so sabilashaha becomes sabilashas. The sa of the suffix, the next word, first akshara sa, joins with this visarga and becomes is. So sabilashasutan prati. సాభిలాషాసుతాన్ ప్రతి సాభిలాషాసుతాన్ ప్రతి సాభిలాషాసుతాన్ ప్రతి. లోభాత్ ప్రత్యుపకారాయ లోభాత్ ప్రత్యుపకారాయ లోభాత్ ప్రత్యుపకారాయ లోభాత్ ప్రత్యుపకారాయ. నన్వేతాన్ కిం న పశ్యసి నన్వేతాన్ కిం న పశ్యసి నన్వేతాన్ కిం న పశ్యసి నన్వేతాన్ కిం న పశ్యసి. తథాపి మమతావర్తే తథాపి మమతావర్తే తథాపి మమతావర్తే తథాపి మమతావర్తే. మోహగర్తే నిపాతితాః మోహగర్తే నిపాతితాః మోహగర్తే నిపాతితాః మోహగర్తే నిపాతితాః. మహామాయా ప్రభావేణ మహామాయా ప్రభావేణ మహామాయా ప్రభావేణ మహామాయా ప్రభావేణ. సంసారస్థితికారిణా సంసారస్థితికారిణా
संसारस्थितिकारिणा तन्नात्र विस्मयः कार्यो तन्नात्र विस्मयः कार्यो तन्नात्र विस्मयः कार्यो तन्नात्र विस्मयः कार्यो योगनिद्रा जगत्पतेः योगनिद्रा जगत्पतेः योगनिद्रा जगत्पतेः योगनिद्रा जगत्पतेः महामाया हरेश्चैषा महामाया हरेश्चैषा महामाया हरेश्चैषा महामाया हरेश्चैषा तया सम्मोह्यते जगत् तया सम्मोह्यते जगत् तया सम्मोह्यते जगत् तया सम्मोह्यते जगत् ज्ञानिनामपि चेतांसि ज्ञानिनामपि चेतांसि ज्ञानिनामपि चेतांसि ज्ञानिनामपि चेतांसि देवी भगवती हि सा देवी भगवती हि सा देवी भगवती हि सा देवी भगवती हि सा बलादाकृष्य मोहाय बलादाकृष्य मोहाय बलादाकृष्य मोहाय बलादाकृष्य मोहाय महामाया प्रयच्छति महामाया प्रयच्छति महामाया प्रयच्छति महामाया प्रयच्छति तया विसृज्यते विश्वम् तया विसृज्यते विश्वम् तया विसृज्यते विश्वम् तया विसृज्यते विश्वम् जगदेतच्चराचरम् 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 सैषा प्रसन्ना वरदा सैषा प्रसन्ना वरदा सैषा प्रसन्ना वरदा सैषा प्रसन्ना वरदा नृणां भवति मुक्तये नृणां भवति मुक्तये नृणां भवति मुक्तये नृणां भवति मुक्तये सा विद्या परमा मुक्तेर् सा विद्या परमा मुक्तेर् सा विद्या परमा मुक्तेर् सा विद्या परमा मुक्तेर् हेतुभूता सनातनी हेतुभूता सनातनी हेतुभूता सनातनी हेतुभूता सनातनी संसारबन्धहेतुश्च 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 सैव सर्वेश्वरेश्वरी सैव सर्वेश्वरेश्वरी सैव सर्वेश्वरेश्वरी सैव सर्वेश्वरेश्वरी राजोवाच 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 राजोवाच
भगवन् काहि सा देवी भगवन् काहि सा देवी भगवन् काहि सा देवी भगवन् काहि सा देवी महामायेति यां भवान् महामायेति यां भवान् महामायेति यां भवान् महामायेति यां भवान् ब्रवीति कथमुत्पन्ना ब्रवीति कथमुत्पन्ना ब्रवीति कथमुत्पन्ना ब्रवीति कथमुत्पन्ना सा कर्मास्याश्च किं द्विज सा कर्मास्याश्च किं द्विज सा कर्मास्याश्च किं द्विज सा कर्मास्याश्च किं द्विज यत्प्रभावा च सा देवी यत्प्रभावा यत्प्रभावा च सा देवी यत्प्रभावा च सा देवी यत्प्रभावा च सा देवी यत्स्वरूपा यदुद्भवा यत्स्वरूपा यदुद्भवा यत्स्वरूपा यदुद्भवा यत्स्वरूपा यदुद्भवा तत्सर्वं श्रोतुमिच्छामि तत्सर्वं श्रोतुमिच्छामि तत्सर्वं श्रोतुमिच्छामि तत्सर्वं श्रोतुमिच्छामि त्वत्तो ब्रह्मविदां वर त्वत्तो ब्रह्मविदां वर त्वत्तो ब्रह्मविदां वर त्वत्तो ब्रह्मविदां वर ऋषिरुवाच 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 नित्यैव सा जगन्मूर्तिस् नित्यैव सा जगन्मूर्तिस् नित्यैव सा जगन्मूर्तिस् नित्यैव सा जगन्मूर्तिस् तया सर्वमिदं ततं तया सर्वमिदं ततं तया सर्वमिदं ततं तया सर्वमिदं ततं तथापि तत्समुत्पत्तिर् तथापि तत्समुत्पत्तिर् तथापि तत्समुत्पत्तिर् तथापि तत्समुत्पत्तिर् बहुधा श्रूयतां मम बहुधा श्रूयतां मम बहुधा श्रूयतां मम बहुधा श्रूयतां मम देवानां कार्यसिद्ध्यर्थं देवानां कार्यसिद्ध्यर्थं देवानां कार्यसिद्ध्यर्थं देवानां कार्यसिद्ध्यर्थम् आविर्भवति सा यदा आविर्भवति सा यदा आविर्भवति सा यदा आविर्भवति सा यदा उत्पन्नेति तदा लोके उत्पन्नेति तदा लोके उत्पन्नेति तथा लोके उत्पन्नेति तदा लोके सा नित्याप्यभिधीयते सा नित्याप्यभिधीयते सा नित्याप्यभिधीयते सा नित्याप्यभिधीयते
योगनिद्रां यथा विष्णुर् योगनिद्रां यदा विष्णुर्योगनिद्रां यदा विष्णुर्योगनिद्रां यदा विष्णुर् जगत्येकार्णवीकृते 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 आस्तीर्यशेषमभजत् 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 कल्पान्ते भगवान् प्रभुः कल्पान्ते भगवान् प्रभुः कल्पान्ते भगवान् प्रभुः कल्पान्ते भगवान् प्रभुः तदा द्वावसुरौ घोरौ तदा द्वावसुरौ घोरौ तदा द्वावसुरौ घोरौ तदा द्वावसुरौ घोरौ विख्यातौ मधुकैटभौ विख्यातौ मधुकैटभौ विख्यातौ मधुकैटभौ विख्यातौ मधुकैटभौ विष्णुकर्णमलोद्भूतौ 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 हन्तुं ब्रह्माणमुद्यतौ हन्तुं ब्रह्माणमुद्यतौ हन्तुं ब्रह्माणमुद्यतौ हन्तुं ब्रह्माणमुद्यतौ सनाभिकमले विष्णोस् सनाभिकमले विष्णोस् सनाभिकमले विष्णोस् सनाभिकमले विष्णोस् स्थितो ब्रह्मा प्रजापतिः स्थितो ब्रह्मा प्रजापतिः स्थितो ब्रह्मा प्रजापतिः स्थितो ब्रह्मा प्रजापतिः दृष्ट्वा तावसुरौ चोग्रौ दृष्ट्वा तावसुरौ चोग्रौ दृष्ट्वा तावसुरौ चोग्रौ दृष्ट्वा तावसुरौ चोग्रौ प्रसुप्तं च जनार्दनम् प्रसुप्तं च जनार्दनम् प्रसुप्तं च जनार्दनम् प्रसुप्तं च जनार्दनम् तुष्टावयोगनिद्रां ताम् तुष्टावयोगनिद्रां ताम् तुष्टावयोगनिद्रां ताम् तुष्टावयोगनिद्रां ताम् एकाग्रहृदयस्थितः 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 विबोधनार्ताय हरेर् विबोधनार्थाय हरेर् विबोधनार्थाय हरेर् विबोधनार्थाय हरेर् हरिनेत्रकृतालयाम् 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 विश्वेश्वरीं जगद्धात्रीम्
विश्वेश्वरीं जगद्धात्रीं विश्वेश्वरीं जगद्धात्रीं विश्वेश्वरीं जगद्धात्रीं स्थितिसंहारकारिणीम् स्थितिसंहारकारिणीं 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 निद्रां भगवतीं निद्रां भगवतीं निद्रां भगवतीं निद्रां भगवतीं अतुलां तेजसः प्रभुः अतुलां तेजसः प्रभुः अतुलां तेजसः प्रभुः अतुलां तेजसः प्रभुः ब्रह्मोवाच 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 त्वं स्वाहा त्वं स्वधा त्वं हि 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 वषट्कारस्वरात्मिका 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 सुधा त्वमक्षरे नित्ये सुधा त्वमक्षरे नित्ये सुधा त्वमक्षरे नित्ये सुधा त्वमक्षरे नित्ये त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता त्रिधा मात्रात्मिका स्थिता अर्धमात्रा स्थिता नित्या अर्धमात्रा स्थिता नित्या अर्धमात्रा स्थिता नित्या अर्धमात्रा स्थिता नित्या यानुच्चार्या विशेषतः यानुच्चार्या विशेषतः यानुच्चार्या विशेषतः यानुच्चार्या विशेषतः त्वमेव सन्ध्या सावित्री त्वमेव सन्ध्या सावित्री त्वमेव सन्ध्या सावित्री त्वमेव सन्ध्या सावित्री त्वं देवी जननी परा त्वं देवी जननी परा त्वं देवी जननी परा त्वं देवी जननी परा त्वयैतद् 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 धार्यते विश्वम् धार्यते विश्वम् धार्यते विश्वम् धार्यते विश्वम् त्वयैतत् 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 सृज्यते जगत् सृज्यते जगत् सृज्यते जगत् सृज्यते जगत् फुल लाइन त्वयैतद्धार्यते विश्वम् त्वयैतत्सृज्यते जगत् त्वयैतद्धार्यते विश्वम् त्वयैतत् सृज्यते जगत् त्वयैतद्धार्यते विश्वम् त्वयैतत्
सृज्यते जगत् त्वयैतद्धार्यते विश्वं त्वयैतत् सृज्यते जगत् त्वयैतत्पाल्यते देवि त्वयैतत्पाल्यते देवी त्वयैतत्पाल्यते देवी त्वयैतत्पाल्यते देवी त्वमत्स्यन्ते च सर्वदा त्वमत्स्यन्ते च सर्वदा त्वमत्स्यन्ते च सर्वदा त्वमत्स्यन्ते च सर्वदा ॐ श्रीजगदम्बार्पणमस्तु। ॐ श्रीजगदम्बार्पणमस्तु।